शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगणेशाय नमः। श्रीमहागणपतिसहस्रनामस्तोत्रम्। मुनिरुवाच कथं नाम्नां सहस्रं तं गणेशोपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देवपूर्वं पुरारातिपुरत्रयजयोद्यमे अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणात् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायमपृच्छदपरिश्रमम्। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं सर्वविघ्नप्रशमनं सर्वकामफलप्रदं ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिप एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणं जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानः पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कको राजपुत्रः शाकलः संमितो मितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुः सलिलपुष्यदन्दभित् उमाङ्गकेलिकुतुकी मुक्तिदकुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीपादगत्याजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नदुष्टशमनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो विभ्राजिनूपुरः पीताम्बरखण्डरदखण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्रातो दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपजः शम्भुहास्यभूः शम्भुतेजा शिवशोकहारी गौरी सुखावहः उमाङ्गमलजलो गौरी तेजो भूस्वध्वनि भवः मर्त्यकायो महानादो गिरिवर। शम्भुवर्ष्मा शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ब्रह्माण्डकुम्भश्चिद्वयोमभालः सत्यशिरोरुहः। जगज्जन्मलयोन्मेष निमेषो अग्न्यर्कसोमदृक्। गिरीन्द्रैकरदो धर्मो धर्मिष्ठः सामबृंहितः। ग्रहक्षदशनो वाणी जिह्वो वासवनासिकः। भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः। कुलाचलांसः सोमार्कखण्डगो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्नवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः। पृथिवीकटिसृष्टिलिङ्गशैलोरुर्दस्रजानुगः। पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः। सद्भक्त्यध्याननिकटः पूजावारिनिवारितः। प्रतापी काश्यपो मन्ता गणको विष्टपीबली। यशस्वी धार्मिको जेता प्रथमप्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्या नित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिप्तमासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृत्तपाष्णिकः। मीनजङ्घश्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिपीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गस्तव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयशूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकां गदः। सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः। रक्तो रक्ताम्बरधरो रत्नमालाविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोषु पल्लवः। श्वेताश्वेताम्बरधरः श्वेतमालाविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं मानुषं पाञ्चरात्रकं। शैवं पाशुपतं कालमूर्खभैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं। बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान्। स्वस्ति हुं फट् स्वथा श्रौषट् वौषट् वषट् समः। ज्ञानं विज्ञानमानन्दो बोधः संवित् समशमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिकः। त्रिधामात्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्मुखमयोपायश्चतुर्वर्णाश्रमाश्रयः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्तमः। पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायणः। पञ्चताळ पञ्चकर पञ्चप्रणवमातृकः। पञ्चब्रह्ममयस्फूर्ति पञ्चावरणवारितः। पञ्चभक्षप्रिय पञ्चबाण पञ्चशिखात्मकः। षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः। षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूर षट्कर्मा षड्गुणः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः। सप्तछन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः। सप्ताब्धिकेलिकासार सप्तमातृनिषेवितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभृत् अष्टपत्राम्बुजासनः। अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः। नवनागासनाध्यासी नवनिध्यनुशासितः। नवद्वारपुरावृत्तो नवद्वारनिकेतनः। नवनाथमहानाथो नवनागविभूषितः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः। द्वादशद्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः। त्रयोदशभिदा भिन्नो विश्वदेवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशाद्यविद्याढ्यश्चतुर्दशजगत्पतिः। साम पञ्चदश पञ्चदशी शीतांशु निर्मलः। तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदश सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधी सृष्टिरष्टादशविधिस्मृतः। अष्टादशलिपिवृष्टिः समष्टिज्ञानकोविदः। अष्टादशान्नसम्पत्तिरष्टादशविजातिकृत्। एकविंशपुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशतत्त्वसम्भूतिरष्टात्रिंशत्कलात्मकः। पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः। पञ्चादशाक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः। नामदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः। अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणिभृत्फणिराजकृतासनः। अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः। चतुरशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः। शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः। अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुत। इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।